शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशः सुमुखो दुर्मुखो नराजो गजाननः भीम प्रमोद अमोद सुरानन्दो मदोत्कटः हेरम्ब शम्बर शम्भुः लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरशूरवरप्रभः महागणपतिर्बुद्धिप्रिय क्षिप्रप्रसादकः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमार गुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रिय सिद्धिपति सिद्धि सिद्धि विनायकः अविघ्नस्तुण्डुरः सिंहवाहनो मोहिनी प्रिय कटङ्गको राजपुत्र शाकलः संमितोमितः कूष्माण्डसामसम्भूति दुर्जयो दुर्जयो जयाः भूपतिर्भुवनानां च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मविप्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियः प्रतिप्रियः हिरण्मयपुरां तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्त सिन्धुसलिलः कोशदन्तभित् उमाङ्ककेलीकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः कदैत्यश्री पादगर्जितक्षितिः सद्योजातः स्वर्णमञ्ज मेखली दुर्निमित्तहृत् दुःस्वप्नदुष्टसमनो गुणीनादप्रतिष्ठितः स्वरूपः सर्वनेत्राधिवासो विभ्राजिनूपुरः पीताम्बरः खण्डरदत्तसंस्थितः चित्राङ्गः श्यामदशनो हालचन्द्रो हविर्भुजः योगाधिपस्तारक्षस्तः पुरुषो गजगकर्णकः